नीपं दृष्ट्वा हरितकपिशं नीपं दृष्ट्वा हरितकपिशं नीपं दृष्ट्वा हरितकपिशं केसरैर्धरूढैः केसरधरूढैः केसरैरर्धरूढैः आविर्भूतप्रथममुकुलाः आविर्भूतः प्रथममुकुलाः आविर्भूतः प्रथममुकुलाः कन्दलीश्चानुकच्छम् कन्दलीश्चानुगच्छम् कन्दलीश्चानुगच्छम् जग्ध्वारण्येष्वधिकसुरभिम् जग्ध्वा दग्धारण्येष्वधि जग्ध्वा भुक्त्वा इत्यर्थः जग्ध्वा दग्ध्वारण्येष्वधिकसुरभिं दग्ध्वारण्येष्वधिकसुरभिं गन्धम् आघ्राय चोर्व्याः गन्धमाग्राय चोर्याः गन्धमाग्राय चोर्याः सारङ्गास्ते जललवमुचः सारङ्गास्ते जललवमुचः सारङ्गास्ते जललवमुचः सूचयिष्यन्ति मार्गम् सूचयिष्यन्ति मार्गम् सूचयिष्यन्ति मार्गम् अत्र नीपं दृष्ट्वा हरितकपिशं केसरैः अर्धरूढैः आविर्भूतप्रथममुकुलाः कन्दलीः च अनुकच्छम् जग्ध्वा अरण्येषु अधिकसुरभिं गन्धम् आघ्राय च ऊर्व्याः ऊर्व्याः पृथ्व्याः ऊर्वी पृथ्वी सारंगाः ते जललवमुचः सूचयिष्यन्ति मार्गम् ते जललवमुचः ते मार्गं सूचयिष्यन्ति इत्येव प्रधानवाक्यमत्र जललवमुक् मेघः जलकणान् मुञ्चते इति जललवमुक् जललवमुक् जलमुक् इत्यपि अस्ति जलमुच्छ मुच्छ जलमुच्छ जललवमुच्छ इत्येव प्रातिपदिकं चकारान्तप्रातिपदिकं चोः इत्यनेन पदान्ते विद्यमानचकारस्य ककारः इति जलमुक् जलमुग् इत्यपि भवितुमर्हति जलमुग् जलमुग् इत्यपि जलमुग् जलमुषो जलमुषः जलमुषं जलमुषो जलमुषः इति के सूचयिष्यन्ति सारंगाः सूचयिष्यन्ति सारंगाः नाम अनेकार्थशब्दः सारंगः सारंगाः भ्रमराः सारंगाः हरिणाः सारंगाः मत्तगजाः इति सारंगाः भ्रमराः जललवमुचः ते मेघस्य तव मार्गं सूचयिष्यन्ति इदमिदानीमेव आगतः मेघः वृष्टिं कृतवान् तत्र यदा आरम्भवृष्टिः भवति वर्षाकालारम्भे या वृष्टिर्भवति तया वृष्ट्या किं किं भवति किं किं संजायते इत्यत्र सूच्यते कविना सारंगाः भ्रमराः नीपं दृष्ट्वा नीपपुष्पं दृष्ट्वा तव मार्गं सूचयिष्यन्ति नीपपुष्पाणि हरितकपिशानि भवन्ति हरितकपिशं नीपं हरित नाम ग्रीन कपिशं नाम ब्राउन ग्रीन एंड ब्राउन ग्रीनिश ब्राउन इति वा अर्धरूढैः केसरैः हरितपुष्पं तत्र पूर्णतया केसराणि पूर्णतया न आगतानि केसराणि किञ्जल्कानि न पूर्णतया आगतानि इति कृत्वा अत्र तत्र हरितानि भवन्ति अत्र तत्र पीतवर्णानि अपि भवन्ति इति कृत्वा अर्धरूढैः अर्ध रुः धातुः रुः टु ग्रो अर्धवर्धितैः अर्धवर्धमानैः इति वा अर्धरूढैः इदानीमेव वृष्टिरागता इदानीमेव तत्र पुष्पाणां विकासः भवति इति कृत्वा तत्र केसराणामपि निर्याणं भवति इति अर्धरूढैः केसरैः हरितकपिशं
तेन कारणेन हरितकपिशं नीपं दृष्ट्वा सारंगाः ते मार्गं सूचयिष्यन्ति। अनेन मार्गेण एव मेघः आगत्य वृष्टिम् आरब्धवान् इति सूचयिष्यन्ति। सारंगाः ते सूचयिष्यन्ति। पुनः सारंगाः सारंगाः इत्यत्र हरिणाः मृगाः अनुकच्छम् आविर्भूत प्रथममुकुलाः कन्दलीः जग्ध्वा जग्ध्वा नाम भुक्त्वा इत्यर्थः अशित्वा भुक्त्वा इत्यर्थः कन्दलीः कन्दली वाइल्ड प्लांट्स श्रब्स अनुकच्छम् जलतीरेषु जलसमीपे इत्यर्थः तत्र विभावसमासः अनुकच्छं कच्छं नाम कच्छः नाम तीरः मार्शलैंड द ड्राई एरिया ऑफ द मार्शलैंड अनुकच्छं तत्समीपे इत्यर्थः तत्समीपे जलतीरे कन्दल्यः आगच्छन्ति कन्दल्यः रुहन्ति तत् कन्दलीः आविर्भूत प्रथममुकुलाः कन्दलीः कन्दलीपुष्पस्य मुकुलाः नाम बड्स् मुकुलाः आगच्छन्ति तदधो विद्यमान पल्लवानि पत्राणि खाद्यन्ते मृगैः हरिणैः इति कृत्वा सारंगाः मृगाः हरिणाः आविर्भूत प्रथममुकुलाः कन्दलीः जग्ध्वा तव मार्गं सूचयिष्यन्ति। इदानीं मेघः आगतः वृष्टिः सञ्जाता प्रथमवृष्टिः सञ्जाता वर्षाकालस्य कन्दलीपुष्पाणि उद्गतानि मुकुलानि तेषां मुकुलानि एव उद्गतानि तदधो विद्यमानपत्राणि वयं खादितुं शक्नुमः इति तत्र कन्दलीपुष्पाणि कुत्र उद्भूतानि भवन्ति आविर्भूतानि भवन्ति मेघस्य मार्गे एव इति मेघस्य मार्गं सूचयिष्यन्ति। आविर्भूत प्रथममुकुलाः कन्दलीः अनुकच्छम् आविर्भूत प्रथममुकुलाः कन्दलीः च जग्ध्वा सारंगाः हरिणाः जलमुचः ते मार्गं सूचयिष्यन्ति। सारंगाः मतंगयाः मत्तगयाः इभाः किं कुर्वन्ति करिणः किं कुर्वन्ति अरण्येषु अधिकसुरभिं गन्धम् आघ्राय ऊर्व्याः अरण्येषु सञ्चरन्ति इभाः कुत्र सञ्चरन्ति अरण्येषु एव अटन्ति अरण्येषु अटन्ति ते किं कुर्वन्ति वप्रक्रीडामपि कुर्वन्ति वप्रक्रीडाम् ऊर्व्याः सैकतं शुण्डेन गृहीत्वा स्वस्य शिर उपरि एव पातयन्ति तेभ्यः पृथिव्याः गन्धम् अति रोचते अत्यधिकं रोचते इति कृत्वा यदा प्रथमवृष्टिः भवति प्रथमवृष्टिः सञ्जायते प्रावृषि प्रथमवृष्टिः सञ्जायते तदा सुरभिः आगच्छति सुगन्धः मृत्सुगन्धः मृत्तिकायाः सुगन्धः भूम्याः पृथिव्याः सुगन्धः आगच्छति अस्मभ्यमपि रोचते गजानां किं वक्तव्यं गजेभ्यः अत्यधिकसुरभिं गन्धम् आघ्राय जलमुचः ते मार्गं सूचयिष्यन्ति इति अर्थः। सारंगाः भ्रमराः भृङ्गाः अर्धरूढैः केसरैः हरितकपिशं नीपं दृष्ट्वा जलमुचस्ते मार्गं सूचयिष्यन्ति। सारंगाः हरिणाः अनुकच्छम् आविर्भूत प्रथममुकुलाः कन्दलीः जग्ध्वा जलमुचः ते
मार्गं सूचयिष्यन्ति सारंगाः मत्तगजाः ऊर्व्याः अधिकसुरभिं गन्धं च आघ्राय जललवमुचः ते मार्गं सूचयिष्यन्ति अग्रे सारंगाः मतंगजाः कुरंगाः भृंगाः वा कुरंगाः नाम हरिणाः कुरंगाक्षी इति देव्याः नाम अस्ति அவனே குரங்கு கண்ணு மாதிரி இருக்குன்னு சொல்லப்படாது மான் கண்ணு மாதிரி இருக்கு அதுக்குதான் குரங்காட்சி हरिणाक्षी इति वक्तुं सारंगश्चातके भृंगे कुरंगे च मतंगजे इति विश्वः अर्धरूढैः एकदेशोद्गतैः केसरैः किंजल्कैः द पोलन உள்ளுக்குள்ளேந்து வருது किंजल्कैः हरितं पालासवर्णं कपिशं कृष्णपीतं च पालासो हरितो हरितिति श्यावस्यात् कपिशो धूम्र धूमलौ कृष्णलोहिते इति च अमरः श्यामवर्णमिति यावत् वर्णो वर्णेन इति समासः हरितकपिशम् इति समासः नीपं स्थलकदम्बकुसुमं पुष्पविशेषः कुसुमविशेषः अथ स्थलकदम्बके नीपस्यात् पुलके इति शब्दार्थे दृष्ट्वा संप्रेक्ष्य विदित्वा इति यावत् तथा कच्छेषु अनूपेषु अनुकच्छम् अव्ययं विभक्तिसमेप इत्यादिना विभक्त्यर्थे अपि भावः जलप्रायम् अनूपं स्यात् अनूपं जलप्रायं जल मार्श्लैंड पुंसि कच्छः तथा विधः इत्यमरः आविर्भूताः प्रथमाः प्रथमोत्पन्नाः मुकुलाः बड्स् यासान्ताः कन्दलीः भूमिकदलीः कन्दलीः कदलीः नाम भूमिकदलीः नाम मश्रूम् इत्यपि अर्थः अस्ति द्रोणपर्णी स्निग्धकन्दा कन्दली भूकदल्यपि इति शब्दार्णवे जग्ध्वा भक्षयित्वा अदो जग्धिः इति जग्ध्यादेशः अद् धातोः त्वान्त रूपं जग्ध्वा इति स जग्धिः इत्येव सग्धिः इत्यभूत् सग्धिः सग्धिः नाम समूह भोजन द सग्धिता सद्दीना इति जग्धिः अदो जग्धिः अद् धातोः जग्धिः इति जग्ध्यादेशः अरण्येषु अधिकसुरभिमति घ्राणतर्पणं दग्धारण्येषु इति पाठे जग्ध्वारण्येषु इति पाठः दग्धारण्यं तु पाठः अस्ति दग्धारण्येषु दावानल जग्ध अरण्येषु किं भवति वृष्ट्यनन्तरं वर्षाकाल वृष्ट्यनन्तरं सबित दावाग्निर्भवति अरण्यं तत्र विशेषसुरभिः निर्याति इति कृत्वा अधिकसुरभिः दग्धारण्येषु पाठे दग्धम् इत्यधिकविशेषः अर्थवशात् कदलीश्च दृष्ट्वा एव इत्यन्वयः द्रष्टव्यः ऊर्व्या भूमेः गन्धमाघ्राय जललवमुचः मेघस्य ते तव मार्गं सूचयिष्यन्ति अनुमापयिष्यन्ति यत्र यत्र वृष्टिकार्यं कन्दलीमुकुलानि कन्दलीमुकुल नीपकुसुमादिकं दृश्यते तत्र तत्र त्वया वृष्टमित्यनुमीयते इति भावः वल्लभदेवः किं वदति नीपं दृष्ट्वा हितकपिशं केसरे अर्धरूढैः आविर्भूतप्रथममुकुलाः कन्दलीश्चानुकच्छम् इतः पर्यन्तं समानं तत्र दग्धारण्येष्वधिकसुरभिं गन्धमाघ्रायथोर्व्याः सारंगास्ते जललवमुचः सूचयिष्यन्ति मार्गं दग्धारण्येषु इति पाठभेदः जललवमुचः पोयकण वर्षिणः तव सारंगाः मयूराः
सारङ्गस्य मयूरः इत्यपि अर्थः अस्ति। सारङ्गाः मयूराः मार्गं सूचयिष्यन्ति, चिह्नैः ऊहिष्यन्ते। नूनम् अनेन पथा अस्मत् सुहृत् जीमूतः आयातः इति। जीमूतः नाम मेघः। सारङ्गाः एवम् ऊहिष्यन्ते, अनेन मार्गेण एव इदमिदानीमेव जीमूतः मेघः आगतः इति। नूनम् अनेन पथा मार्गेण अस्मत् सुहृत् अस्मत् सखा जीमूतः मेघः आयातः आगतः इति। तैः हि मेघात् तोयकणाः पातव्याः इति तदनुसरणम्। एतद् दृष्ट्वैव मेघात् तोयकणाः पातव्याः इति तदनुसरणम्। स्वादादि हृतचित्तत्वात् व्रजन् च असौ तैः न लक्षितः इति मार्गोन्नयनम्। मार्गः इति अत्र किमर्थं वक्तमिति चेत् स्वादादि हृतचित्तत्वात्, स्वादादि हृत बहु स्वादिष्टमस्ति इति हृतचित्तत्वात् मेघस्य हृदङ्गम विषयान् अत्र रम्य विषयान् अत्र प्रेक्ष्य सः व्रजन् तत्र गच्छन् असौ मेघः तैर्न लक्षितः, तैः उपलक्षितः न भवेत् इति मार्गोन्नयनं। मार्गे एव तव नेत्रे स्याताम् इत्येव। तत्र किं कृत्वा सूचयिष्यन्ति इति चिह्नानि आह। किं कृत्वा? अर्धं रूढैः सामि पक्वैः, रूढैः नाम पक्वैः, सामि नाम अर्धं, सामि नाम सामि कृतम् अर्धकृतम् इत्यर्थः। केसरैः हरितकपिशं नीलपिङ्गं नीपकुसुमं दृष्ट्वा तद्धि वर्षासु नवजलपातं विना न जायते। नीपकुसुमानि न वर्धन्ते न रुहन्ति इत्यर्थः। नूतन जलपानेन एव भवति इत्यर्थः। तथा आविर्भूतप्रथममुकुलाः उत्पन्नाद्यकोरकाः कन्दलीलताः अनुकच्छं तीरसमीपे दृष्ट्वा ता हि वर्षासु फुल्लन्ति विकसन्ति। फुल्लन्ति नाम विकसन्ति इत्यर्थः। तथा दग्धारण्येषु निदाघपृष्ठ नाम दग्ध निदाघपृष्ठ काननेषु अरण्येषु अधिकसुरभिं गन्धं पृथिव्याः आघ्राय सिंहित्वा जलकणपाताद्धि तत्र सौगन्ध्याविर्भावः जललवमुचः इति मेघविशेषणं, न तु जसन्तं। जललवमुच इति तत्र विसर्गः नास्ति। अत्र स वदति हे मेघ इति मेघविशेषणं, न तु जसन्तं। जसन्तं नाम बहुवचनं नास्ति इत्यर्थः मेघविशेषणम्। अस्तु, एकवारं पुनः पठामः। नीपं दृष्ट्वा हरितकपिशं केसरैर्धरूढैः आविर्भूतप्रथममुकुलाः कदलीश्च अनुगच्छन् दग्धारण्येष्वधिकसुरभिं गन्धमाघ्राय जोर्व्याः सारङ्गास्ते जललवमुचः सूचयिष्यन्ति मार्गम्।